तत्त्वं यजुर्वेदस्वरूपं श्री महालक्ष्मी प्रीत्यर्थे मध्यम चरित्र होमे विनियोगः। ओम ह्रीं महालक्ष्मी चंडिकासनाय नमः। ओम ह्रीं महालक्ष्मी चंडिकामूर्तये नमः। ध्यान अक्षस्रः परशुङ्गलेषु कुलिशं पद्मं धनुष्कुण्डिका दण्डं शक्तिमसिं च धर्मजलजं घण्टां सुराभाजनं शूलं पाशु सुदर्शने चतुर्दीं हस्तैः प्रसन्नारणा सेवे शैरिवमग्निमिह महालक्ष्मीं सरोजस्थिताम्। ओम ह्रीं महालक्ष्मी चण्डिकायै विच्चे। ओम महिषासुरसैन्य निग्रह। ओम द्वितीयोऽध्यायः। ओम ह्रीं ऋषिरुवाच स्वाहा देवासुरमहोद्युद्धं पूर्णमप्रशतं पुरा महिषेऽसुराणामधिपे देवानां च पुरन्दरे स्वाहा तत्रासुरैर्महावीर्ये देवसैन्यं पराजितं कृत्वा च सकलान् देवान् इन्द्रो भून्महिषासुरः स्वाहा ततः पराजिता देवा पद्मयोनिं प्रजापतिं पुरस्कृत्य गतास्तत्र यत्रेष गरुडध्वजौ स्वाहा यथा वृत्तं तयोस्तत्तं महिषासुरचेष्टितं हृदशा कथयामासुर्देवा विभवविस्तरं स्वाहा सूर्येन्द्राग्निलेन्दूनां यमस्य वरुणस्य च अन्येषां चाधिकारान् स स्वयमेवाधितिष्ठति स्वाहा स्वर्गान् निराकृता सर्वे देवगणा भुवि विचरन्ति यथा मर्त्या मनिषेण दुरात्मना स्वाहा एतत्त्वकथितं सर्वमहरारिविशेषितं शरणं वप्रपन्नास्मो वदस्तस्य चिन्तितां स्वाहा नित्यं निशम्य देवानां वशांसि मधुसूदनः ककारकोपमशम्भुश्च प्रकृतिकुटिलाननौ स्वाहा ततोऽतिकोपपूर्णस्य चक्रिणो वदनात्ततः निश्चक्राममहत्तेजो ब्रह्मणः शङ्करस्य च स्वाहा अन्येषां चैव देवानां चक्रादीनां शरीरतः निर्गतलसु महत्तेजस्तच्छैत्यं समगच्छत स्वाहा अतीव तेजसकूटं ज्वलन्तमिव पर्वतं तदुषुस्ते सुराः तत्र चारा व्याप्तदिगन्तरं स्वाहा अतुलं तत्र तत्तेजः सर्वदेव शरीरजम् एकस्तं तदपूर्णानि व्यापनो प्रत्रयं द्विषा स्वाहा यदपूच्छां भवं तेजस्तेनाजायत तन्मुखं यान्तेनशा भवन्त्येषा बाहवो विष्णुतेजसा स्वाहा सौम्येन स्तनयोर्युग्मं मध्यं च इन्द्रेण चाभवत् वारुणेन च जङ्घोरुनिलं वत्तेजसा भुव स्वाहा ब्रह्मणस्तेजसा पातौ तदङ्गुल्योऽग्रतेजसा वसूनां च कराङ्गुल्यकौबेरेण जनासिका स्वाहा तस्यास्तुनसा सम्भूता प्राजापत्येन तेजसा नयनस्थितियं यज्ञे तदा पावकतेजसा स्वाहा रोदसन्ध्ययोर्तेजश्रवणामनिलस्य च अन्येषां चैव देवानां सम्भवस्तेजसां शिवा स्वाहा ततः समस्तदेवानां तेजो राशिसमुद्भवां तां विलोक्य पदं प्रापुरवरामनिषार्थिता स्वाहा शूलं शूलाग्निष्पृश्य ततो तस्येति नाकुरुत् शङ्खं कृष्णसमुत्पाद्य चक्रतः स्वाहा शङ्खं च वर्णं शक्तिं ततो तस्यैकुताशनः मारुतो दत्तवां शापं बाणपूर्णे तथेषु ते स्वाहा वज्रमिन्द्रसमुत्पाद्य पुरुषादमराधिपः ततो तस्यै सहस्राक्षो घण्टामैरावताग्रजा स्वाहा कालदण्डाद्यमोदण्डं पाशं शाम्बुकविर्ददौ प्रजापतिश्चाक्षमालां ततो ब्रह्माकमण्डलं स्वाहा समस्तरोमकूपेषु नदिरश्मीन् दिवाकरः कालश्च दत्तवान् खड्गं तस्या शर्म च निर्मलं स्वाहा क्षीरोदक्षामलं हारमदरेकताम्बरे चूडामणिं तथा दिव्यं कुण्डले कटकानि च स्वाहा अर्धचन्द्रं तथा शुभ्रं केयूरान् सर्वबाहुषु नूपुरौ विमलौ तत्त्वत्रैवेयकमनुत्तमं स्वाहा अङ्गुलीयकरत्नानि समस्तास्मङ्गुलीषु च विश्वकर्मा ततौ तस्यै परशुं चातिनिर्मलं स्वाहा अत्राण्यनेकरूपाणि तथा वेद्यं च दंशनम् अम्लानपङ्कजामालां शिरस्युरसि चापरां स्वाहा अदलज्जलितस्तस्यै पङ्कजं चातिशोभनम् हिमवान् वाहनं सिंहं रत्नानि विविधानि च स्वाहा
ददावशून्यम् सुरया पानपात्रम् धनाधिपः शेषश्च सर्वनागेशो महामणिविभूषितम् स्वाहा नागहारम् ददौ तस्यै तत्तेय पृथिवीमिमाम् अन्यैरविसुरैर्देवी भूषणैरायुधैस्तथा स्वाहा सम्मानिताननाथोच्चै साट्टहासम् मुहुर्मुहुः तस्यानादेन घोरेण कृस्तमापूरितम् नभः स्वाहा अमायताति महता प्रतिशब्दो महानुभूत् चुक्षुः सकला लोका समुद्राश्च च कम्पिरे स्वाहा यशालवसुताशेलु सकलाश्च महीधराः जयेति देवाश्च मुदातामूसु सिंहवाहिनीम् स्वाहा तुष्टुपुर्मुनयश्चैनाम् भक्तिनम्रात्ममूर्तयः दृष्ट्वा समस्तम् संक्षिप्तम् त्रैलोक्यममरारय स्वाहा सन्नद्धा किल सैन्याते समुत्तस्तुरुधायुधाः आहिमेतदविक्रोधादाभाष्य महिषासुर स्वाहा अभ्यतावत तम् शब्दम् शेषैरसुरैकृतः सदर्श ततो देवीम् व्याप्तलोकत्रयम् पिशा स्वाहा पादाक्रान्त्यानरभुवम् किरीटो लिखिताम्बराम् शोभिताशेषपातानाम् धनुज्जानिस्वनेन ताम् स्वाहा दिशो भुजसहस्रेण समकार्यसंस्थिता तथा प्रवृते युद्धम् तया देव्या सुरद्विषाम् स्वाहा शस्त्रास्ते बहुधा मुक्तैरादीविगदिगन्धर महिषासुरसेनानी चक्षुराख्यो महासुर स्वाहा यूते चामरश्चान्ये चतुरङ्गबलान्वितः तथा नामोत्रे षड्भिर्दग्धाख्यो महासुर स्वाहा नामाञ्च सहस्रेण महाहनुः पञ्चाशद्भिश्च नियुतैरसिलो मा महासुर स्वाहा अयुतानां षड्भिर्बाष्कलो युधेरणे सहस्रोभैरणैकैपरिवारितः स्वाहा कृतो रथानां घोर्याच युध्ये तस्मिन् न युध्यत विडालाख्यो युतानां च पञ्चाशद्भिरथायुतैः स्वाहा युगे संयुगे तत्र रथानां परिवारितः अन्ये च तत्रायुतशो रथनागहयैर्वृताः स्वाहा युयुधः संयुगे देव्या सह तत्र महासुराः कोटिकोटिसहस्रैस्तु रथानां दन्तिनां तथा स्वाहा हयानां च वृतो युद्धे तत्रापोन्महिषासुरः तोमरैर्बिन्दिवारैश्च शक्तिभिर्मुसलैस्तथा स्वाहा युयुधः संयुगे देव्या खड्गे परशुपट्टिशैः केचित् चिक्षुभो शक्ति केचित् पाशां तथा परे स्वाहा देवीं खड्गप्रहारैस्तु देताम् हन्तुम् प्रचक्रमुः सापि देवी तपस्तानि शस्त्राणि चण्डिका स्वाहा लीलयैव प्रशिक्षेतनिहस्त्राध्वपरिषणे अनायस्तानना देवी स्तूयमानासुरश्रिभिः स्वाहा उमोचासुरदेहेषु शस्त्राण्यस्त्राणि चेश्वरे सोऽपि क्रुद्धो दुर्धटो देव्या वाहनिकेसरी स्वाहा चकारासुरसैन्येषु अनेकविबहुताशनः निःश्वासान्मुमुचेयां च युध्यमानारणैर्विका स्वाहा तयेव सद्यसम्भूता गणा शतसहस्रशः योधुस्ते परशुभिर्भिन्दिभाराशिभट्टिशैः स्वाहा नाशयन्तो सुरगणान् देवी शक्तिमबृंहिताः अवादयन्त पटहान् गणाः स्वाहा मृदङ्गाञ्च तथैवान्ये तस्मिन् युद्धमहोत्सवे ततो देवी त्रिशूलेन गदया शक्तिवृष्टिभिः स्वाहा खड्गादिभिश्च शतशो निजगानमहासुरान् पातयामास चैवान्यान् कण्ठास्वनविमोहितान् स्वाहा असुरान् भुविपाशेन वत्पाशान्यानकर्षयत् केचिद्विदाहताः तीक्ष्णैः खड्गपातैस्तथा परे स्वाहा विबोधितानि पादेन गदया भुविशेरते येमुश्च केचिद्रुतिरम् मुसलेन वृषम् हता स्वाहा केचिन्निपतिता भूमौ भिन्ना शूलेन वक्षसि निरन्तरा शरौखेन कृता केचित्त्रणाजिरे स्वाहा शेनानुकारिणः प्राणान् मुमुचुसृजशार्दनाः केषाम् चित्पाहवच्छिन्ना छिन्नग्रीवास्तथा परे स्वाहा याम् श्रेतुरन्येषामन्ये मध्ये विदारिकाः विच्छिन्नजङ्काः स्वपरे वेतुरूप्या महासुराः स्वाहा शरणान्येषु देव्यान्विदाकृताः छिन्ने विजान्ये शिरसि कण्ठा पुनरुत्थिताः स्वाहा कबन्दायुयुर्देव्या गृहीत परमायुधाः नन्दुश्चापरे तत्र युद्धे तोल्यलयाश्रिताः स्वाहा कबन्दाचिन्नशिरशट्टशत्रुजुटिपाणयः
तिष्ठतिष्ठेति वाचन्तो देवी मन्ये महासुरा स्वाहा पालितैरतनागाश्वैरसुरैश्च वसुन्धरा अगम्या सा भवत्तत्र यथा भूत्समहारणः स्वाहा शोणितौका महानव्यसत्यति तत्र कृशुश्रुवुः मध्ये चासुरसैन्यस्य वारणासुरवासिनां स्वाहा क्षणेन तन्महासैन्यमसुराणां कृताम्बिका निन्ये क्षयं यथा भग्निस्तृणदारुमहाशयं स्वाहा शतसिंहो महानादरुद्धृदन्दुककेसरः शरीरे व्योमराजीनामसूनिकुलशिल्पते स्वाहा लेव्या गणेशतैस्तत्र रसं युक्तं महासुरैः यथैषां तु तुषोक्तेवा पुष्पवृष्टिमुषोदिभिः स्वाहा सत्या सन्तु यजमानस्य कामाः ॐ नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रगत्यै भद्रायै नियता प्रणतास्मता ॐ ह्रीं शान्तायै सायुधायै शक्तिकायै समदिवारायै सवाहनायै लक्ष्मीबीजाभिक्षात्रै महालक्ष्मै ताम्बूलसहित कुङ्कुमाक्षतपुष्पसहित नारिकेलफलमहाहुतिं समर्पयामि नमः स्वाहा वौषट् ॐ अनेन दिव्यमङ्गलहोमेन भगवती महिषासुरसैन्यनिग्रहप्रतिपादिनी एकोनसप्ततिमन्त्रात्मिका द्वितीयाध्याय देवता ललिताखिलकामनापूर्तिः दिव्याभिरामकल्याणमूर्तिः सुरसुरादिविश्वसंस्कृतकीर्तिः शुभमङ्गलपुण्यसौन्दर्यदीप्तिः श्रीमहालक्ष्मी चण्डिका प्रियता जय महालक्ष्मी जय सरोजस्थिते जय पद्मासने जय विष्णुवक्षस्थलस्थिते जय सकलकार्य जयप्रदे ॐ नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियता प्रणतास्मता The second chapter, third chapter will start now. Before that, do the third chapter sponsor. Om Tritiyadhyayarambhe Om Hrim Shankari Chandikashanaya Namaha Om Hrim Shankari Chandika-मूर्तये नमः ध्यानम् उद्यन्तां सहस्रकन्तिपूर्णिकौमां शिरोमालिकां रक्तादितपयोधरां जपवटीं विद्याभीतिं वरम् हस्ताब्जे ददतीं त्रिनेत्रविलसत्पत्रारविन्दश्रियम् देवीं भद्रहिमाञ्जुरत्नमकुटां वन्दे रविन्दस्थिताम् ॐ ह्रीं ॐ ह्रीं शङ्करी चण्डिकायै नमः ॐ नवाक्षरी महिषासुरनिग्रह प्रतिपादिनी चत्वारिंशन्मन्त्रात्मिकां भगवतीं तृतीयाध्याय देवतां देवीं शङ्करीं ध्यायामि आवाहयामि आसनात् उपचारान् समर्पयामि आज्योपहारं निवेदयामि सर्वोपचारान् समर्पयामि तृतीयाध्याय चतुश्चत्वारिंशन्मन्त्रेण होमयेत् ॐ निहन्यमानं तत्सैन्यमहरोप्यमहासुरः सेनानिचिक्षुरक्कोपाध्ययो योद्धुमताम्बिकां स्वाहा स देवीं शरवर्षेण ववर्षसमरे सुरः यथा मेरुगिरे शृङ्गं तोयवर्षेण तोयतः स्वाहा तस्य चित्वा ततो देवी लीलयैव शरोत्तरान् जगानदुरगान् बाणे यन्तारं चैव वाजिनां स्वाहा चिच्छेदतनुसद्योद्वलं चाभिसमुचितं विव्याधचैव गात्रेषु छिन्नधन्वानमाशुभैः स्वाहा सचिन्नधन्वा विरतो हताश्वो हतसारथिः अभ्यदावदतां देवीं
रक्तचर्मधरोऽसुरः स्वाहा सिंहमाहत्य खड्गेन तीक्ष्णधारेण मूर्धनि आजगानभुजे सव्ये देवीमप्यतिवेगवान् स्वाहा तस्या खड्गो भुजम् प्राप्य पपारनृपनन्दन ततो जग्राह शूलम् स गोपासरुणलोचन स्वाहा शिक्षेपतस्तत्तु भद्रकार्या महासुरः जाज्वल्यमानम् तेजो वीरविबिम्बविवाम्बरा स्वाहा दृष्ट्वा तदा परशूलम् देवी शूलममुञ्चत तच्छूलम् च तथा तेन नीतम् स च महासुरः स्वाहा अते तस्मिन् महावीर्ये महिषस्य च मूपतौ आजगामगजारूढश्चामरस्कृतशार्दनः स्वाहा सोऽपि शक्तिम् मुमोचात देव्या तामम्बिकाधृतम् हुङ्काराभिहताम् भूमौ पातयामास निष्प्रभाम् स्वाहा भग्नाम् शक्तिम् निपतिताम् दृष्ट्वा क्रोधसमन्वितः शिक्षेप चामरः शूलम् बाणैः तदभिषाक्षिणः स्वाहा रथसिंहसमुत्पत्य गजकुम्भान्तरे स्थितः बाहुयुद्धेन युयुधे तेनोच्चैत्रदशारिणा स्वाहा युध्यमानौ ततस्तौ तु तस्मान् नागान् महीम् गतौ युयुधादेति संरक्तौ प्रहार